गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः। श्रीरामकृष्णः कदाचित् बहुकालात् पूर्वम् अहं भृशं व्याधिग्रस्तः आसम्। तदा रोगम् उपशमय इति भगवती प्रार्थनीया इति मयि इच्छा जाता। किन्तु अहं स्वस्य कृते प्रार्थयितुं न शक्तवान्। अहं ताम् अवदं, हे मातः, मम रोगस्य विषये त्वाम् आवेदयितुं हृदे माम् उक्तवानस्ति इति। अन्यत् किमपि वक्तुं न शक्तवान्। तथा वचनसमये मम स्मरणे सहसा एशियाटिक् सोसैटेः वस्तुसङ्ग्रहालये तन्त्रीभिः बद्ध्वा स्थगयितस्य अस्थिपञ्जरस्य चित्रम् आगतम्। सपदि तां प्रार्थितवान्, हे मातः, तव नामगुणकीर्तनं कुर्वन् कालयापनं करणीयम् इति मम इच्छा अस्ति। अतः मम एतत् शरीरं तदस्थिपञ्जरवत् सम्यक् दृढं तन्त्रीभिः बद्ध्वा स्थापय इति। सिद्धीनां कृते प्रार्थयितुं तु मया नैव शक्यते। सिद्धीः प्राप्तुं भगवतीं प्रार्थयितुं कदाचित् हृदे माम् अवदत्। तदा तस्य वशे स्थितः अहं तस्य इच्छानुगुणं देवालयं गतवान्। तदा अग्निमान्द्यरोगपीडिता 30 वर्षीया वा 35 वर्षीया वा वेश्या मलविसर्जनं कुर्वती अस्ति इव एकम् अलौकिकदर्शनं मया लब्धम्। सिद्धिः तस्याः मलसमाना इति भगवती माम् आवेदितवती। हृदे मह्यम् एतादृशसूचनां दत्तवान् इति तस्मै किञ्चित् अहं कुपितवान्। इदानीं रामतारणः गायन्नस्ति। दीनतारिणी दुरितवारिणी सत्वरजस्तमस्त्रिगुणधारिणी सृजनपालननिधनकारिणी सगुणनिर्गुणसर्वस्वरूपिणी त्वं हि काली तारा परमा प्रकृतिः
त्वं हि व्योम व्योमकेश प्रसविनी, त्वं हि भूजलानिलानलाः, त्वं हि व्योम व्योमकेश प्रसविनी। एतद्गीतं श्रुत्वा परमहंसः भावाविष्टः अभवत्। रामतारणः इतोपि द्वित्र गीतानि गीतवान्। गानं समाप्तम्। भक्ताः बहवः भावाविष्टाः सन्ति, निःशब्दम् उपविष्टाः सन्ति। लघुनरेन्द्रः ध्यानमग्नः अस्ति। सः दारुखण्डवत् उपविष्टः अस्ति। तं परमहंसः अङ्गुल्या निर्दिशन् डाक्टर् सर्कारम् अवदत्, एतदीयम् अतीवशुद्धहृदयम्, विषयबुद्धिः अस्य हृदयं किञ्चिदपि न स्पृष्टवती इति। डाक्टर् सर्कारः नरेन्द्रं प्रति पश्यन्नस्ति। सः इतोपि ध्यानस्थः एव अस्ति।